अथ श्री लक्ष्मीनारायणाष्टकम्। श्रीगुरुभ्यो नमः। हरि ओम्। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् आशेषजगदाधारं लक्ष्मीनारायणं भजे। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् आशेषजगदाधारं लक्ष्मीनारायणं भजे। अपारकरुणाम्बोधिम् आपद्बान्धवमच्युतम् आशेषदुःखशान्त्यर्थम् लक्ष्मीनारायणं भजे। अपारकरुणाम्बोधिम् आपद्बान्धवमच्युतम् आशेषदुःखशान्त्यर्थम् लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् आशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् आशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् आशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् आशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदच्चित् सर्वजन्तूनाम् आधारं वरदं परम् आशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदच्चित् सर्वजन्तूनाम् आधारं वरदं परम् आशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् आशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् आशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् आशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् आशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमखरम् आशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमखरम् आशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम्
विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति इति श्री नारायणाष्टकं सम्पूर्णम्। श्रीकृष्णार्पणमस्तु।